ताई. ओम विश्वं विश्ववषटकारो भूतभव्य भवत्प्रभुः भूतकृद्भूतभूतभ्राओ भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमा गतिः अव्ययपुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदान्नेता प्रधानपुरुषेश्वरः नारसिंहवत् श्रीमान् केशवपुरुषोत्तमः सर्वशर्वशिवस्थाणुर् भूतादिर्निधिरव्ययः शम्भो भावनो भर्ता प्रभुव प्रभुरीश्वरः स्वयंभुः शम्भुरादित्य पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभोमरप्रभुः विश्वकर्मा मनुस्रष्टा स्थविष्टस्थविरो ध्रुवः अग्राह्य शाश्वतकृष्णो लोहिताक्षप्रदर्दनः प्रभुतस्त्रिकुब्धाम पवित्रं मङ्गलं परम् ईशान प्राणद प्राणो ज्येष्ठ श्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुराधर्ष कृतज्ञ कृतिरात्मवान् सुरेश शरणं शर्म विश्वरेता प्रजा भवः अह संवत्सरो व्याल प्रत्यय सर्वदर्शनः अजः सर्वेश्वर सिद्ध सिद्धिदः सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिसृतः वसुर्वसुमनः सत्य समात्मा संमितः समः अमोघ पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिषु चेष्टवः अमृतः शाश्वतस्थाणुर्वरारोहो महातपः सर्वगः सर्वविद्वानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदं व्यङ्गो वेदांगो वेदवित् कविः लोकाध्यक्षसुराध्यक्षो धर्माध्यक्ष कृता कृतः चतुरात्मा चतुर्व्युवश् चतुर्द्रंश्च चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनप्रांशुर् अमोघ शुचिरुर्जितः अतीन्द्रियसंग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्य सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाधृतिः अनिर्देश्यो श्रीमान् अमेयात्मा महादृदु महेश्वासो महीभर्ता श्रीनिवास सताङ्गतिः अनिरुद्धसुरानन्दो गोविन्दो गोविदम्पतिः मरीचिर्दमनोहंस सुपर्णो भुजकोत्तमः हिरण्यनाभसुतपा पद्मनाभ प्रजापतिः अमृत सर्वदृक्सिंह संधाता सन्धिमान् स्थिरः अजो दुर्मर्षणशास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुत्तमो धाम सत्य सत्य पराक्रमः निमिषो निमिषस्रग्वि वाचस्पतिरुदारधिः अग्रणीर्ग्रामणि श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षस सहस्रपात् आवर्तनो निवृत्तात्मा संवृत्तः समप्रदर्दनः अहः संवर्धको वह्निर् अनिलो धरणीधरः सुप्रसाद प्रसन्नात्मा विश्वदुक् विश्वभुक् विभुः सत्कर्ता सत्कृतिः साधुर्जहन्नुर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्ट शिष्टकुशुचिः सिद्धार्थ सिद्ध संकल्प सिद्धिद सिद्धि साधनः वृषाही वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तश्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः शिपिविष्टप्रकाशनः ओजस्तेजस् द्युतिधर प्रकाशात्मा प्रतापनः रुद्धस्पष्टाक्षरो मन्त्र चन्द्रांशुर्भास्करद्युतिः अमृतांशुद्भो भानुः शशबिन्दुः सुरेश्वरः औषधे जगतस्येतु सत्यधर्मपराक्रमः भूतभव्यभवन्नाथ पवन पावनो नलः कामः कामकृत्कान्तः
काम कामप्रद प्रभुः युगाकृतवर्तो युगादिकृतयुगावर्तो नैकमायो महाशणः अदृश्यो व्यक्तरूपश्च सहस्रजित् इष्टो विशिष्टशिष्टेशः शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युत प्रथित प्राणदो वासव नुजः अपान निधिर्धिष्ठानम् अप्रमत्त प्रतिष्ठितः स्कंदधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेव पुरन्दरः अशोकस्तारणस्तार शूर शौरिर्जनेश्वरः अनुकुलशतावर्त पद्मनिपेक्षणः पद्मनाभोरविन्दाक्ष पद्मगर्भशरीरभृत् महर्दिरुद्धो रुद्धात्मा महाक्षो गरुडध्वजः अतुलशर्भो भीमः समयज्ञो हविर्हरिः सर्वलक्षण्यलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगवानमिताशनः उद्भक्षोभनो देव श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहा व्यवसायो व्यवस्थान संस्थानस्थानदो ध्रुवः परर्दति परं स्पष्ट स्तुष्ट पुष्ट शुभे क्षणः रामो विरामो विरजो मार्गो नीयो नेनः वीरशक्तिमतां श्रेष्ठो धर्म विदुत्तमः वैकुण्ठ पुरुष प्राणद प्रणव पृथुः हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतु सुदर्शन काल परमेष्टि परिग्रहः उग्र संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थानुर प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विन्नस्थविष्टो भूर्धर्मयूपो महामखः नक्षत्रनेमि नक्षत्री क्षामः समीहनः यज्ञ इज्यो महीजश्च क्रतुं सत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुव्रतः सुमुखः सूक्ष्मः सुघोष सुपदः सुहृत् मनोहरोजित क्रोधो वीरबाहुर्विदारणः स्वापनस्वशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वसी रत्नगर्भो धनेश्वरः धर्मकृद्धर्मी सदसक्षमक्षरम् अविज्ञाता सहस्राशुर्विधाता कृतलक्षणः गभस्तिनेमि सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्य पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरि दक्षिणः सोमपो मृतपः सोम पुरुजित् पुरुसत्तमः विनयोज सत्तसन्धो दाशारः सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्भो निधिरनन्तात्मा मोहो दधिशयन्तकः अजो महारस्वाभाव्यो जितामित्रप्रमोदनः आनन्दो नन्दनो नन्द सत्यधर्मा त्रिविक्रमः महर्षिक कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदस्त्रीदशाध्यक्षो महाशृङ्गकृतान्तकृत् महावराहो गोविन्दस् सुषेण कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेदास्वाङ्गोजितः कृष्णो दृढसङ्कर्षणोच्युतः वरुणो वारुणो वृक्षपुष्कराक्षो महामनः भगवान् भगानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सुधन्वाखण्डपरशुर्दारुणो द्रविडप्रदः दिविस्पृक् सर्वदृग्व्यासो वाचस्पतिर्यो निजः त्रिसामासामगस्साम निर्वाणं भेषजग्भिषक् सन्न्यासकृच्छमशान्तो निष्ठा शान्तिपरायणम् शुभाङ्गशान्तिदस्रष्टा कुमुदकुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकुच्छिवः श्रीवत्सवक्षा श्रीनिवास
श्रीपती श्रीमन्तं वरः श्रीधश्रीश श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेयस श्रीमल्लोकत्रयाश्रयः सोक्षसङ्गशतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिचिह्न संशयः उदीर्णः सर्वतक्षुर् अनीश शाश्वत स्थिरः भूषयो भूषणो भूतिर्विशोकशोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथ प्रद्युम्नो मितविक्रमः कालनेमिनिहा वीरश् शौरिशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशया हरिः कामदेव कामपालक कामीकान्धक कृतागमः अनिर्देश्यपुर्विष्णु वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद् ब्रह्म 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 विवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्राह्मण ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुं महायज्वा महायज्ञो महाहविः स्तव्यस्तव्यप्रियस्तोत्रस्तुतिस्तोतारणप्रियः पूर्णपूरयिता पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमना हविः सद्गतिः सत्कृतिः सत्ता सद्बुद्धिः सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः भूतावासो वासुदेवः सर्वासु निलयो नलः दर्पः दर्पदो दृप्तो दुर्धरोऽथापराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिर्मूर्तिमान् अनेकमूर्तिर्नव्यक्तः शतमूर्तिशताननः एकोनैकसवक्कः किं यत्तत्पदमुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरः विषमशून्यो धृताशिरश्चलच्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकधु सुमेधा मेधजो धन्यः सत्यमेधाधराधरः तेजोरुषोदुतिधर सर्वशस्त्रमृताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरुत्तिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरार्या शुभांगो लोकसारंगसुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरसुन्दो रत्ननाभस्सुलोचनः अर्को वाजनशृङ्गी जयन्तः सर्वविजयी महारुदो महाकर्तो महाभूतो महानिधिः कुमुदः कुन्दरकुन्दः पर्जन्य पावनो नीलः अमृतांशोऽमृतवसु सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतसिद्धः शत्रुजिच्छत्रुपादापनः न्यग्रोदोदुम्बरोषस्तश्चानुरान्ध्रनिषूदनः सहस्राच सप्तजिह्म सप्तैधा सप्तवाहनः अमूर्तिर्नघो चिन्त्यो भयकृद्भयनाशनः अणुर्बृहत्कृशस्थूलो गुणबृन्निर्गुणो महान् अधृतस्वधृतस्वस्थ प्राग्वंशो वंशवर्धनः भारभूत्कथितो योगी योगीशः सर्वकामदः आश्रमक्षमश्यामस् सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्राय प्रियार्होर्य प्रियकृत् प्रीतिवर्धनः विहाय सद्गति ज्योतिस् सुरुचिर्हुतभुग् विभुः रविर्विलोचनः सूर्य सविता रविलोचनः अनन्तो हुतभुग्भोक्ता सुखदो नैकजो ग्रजः अनिर्विन्नः सदा मर्षि लोकाधिष्ठानमद्भुतः
सनात सनातनमः कपिरप्ययः स्वस्ति कृत स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः अरोद्रकुण्डली चक्री विक्रमरुजितशासनः शब्दादिगशब्दसः शिशिरशर्वरीकरः अक्रूरप्रेषलो दक्षो दक्षिणक्षमिणो वरः विद्वत्तमो वीतभयपुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवन पर्यवस्थितः अनन्तरूपोऽनन्तश्रीर् जितमन्युर्भयापहः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः जननो जनजन्म अनादिर्भूर्वो लक्ष्मीः सुवीरो रुचिराङ्गनः गदः जननो जन्म जन्मादिर् भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहासप्रजागरः ऊर्ध्वसत्पथाचार प्राणद प्रणवपनः प्रमाणं प्राणनिलय प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्ममृत्युजरातिगः भूर्भुवस्वस्तरुस्तारस् सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृत् यज्ञकृत् यज्ञि यज्ञभुक् यज्ञसाधनः यज्ञान्तकृति यज्ञ गुह्य अन्नमन्नाद एव च आत्मयोनि स्वयं जातो वैखानसामगायनः देवकीनन्दनश्रेष्ठा क्षितीशपापनाशनः शङ्खवृण्यनन्दकी चक्री शारङ्गधन्वा गदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः शङ्खवृण्यनन्दकी चक्री शारङ्गधन्वा गदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुध ओम नमः इति. जय श्री कृष्ण.